ओम श्रीगुरुभ्यो नमः। हरिः ओम। प्राक्कक्षायाम् आख्यातस्य कर्तृबोधकत्वे किं प्रमाणम् इत्यत्र विषद्वयमुक्तं। प्रश्नोपपादकधर्मज्ञानार्थं प्रथमान्तपद अध्याहारार्थं च आश्रयज्ञानम् अवश्यं वाच्यम् इत्यनेन तत्र धर्मिज्ञानं भवत्येव, आश्रयज्ञानं भवत्येव इत्येवं प्रश्नोपपत्तिरेव तत्र प्रमाणम् इत्येवम् अंशः निरूपितः आसीत्। इदानीं व्याख्यानं पश्यामः। अस्मन्मते तु सत्यपि तिङः भावनावाचित्वे पक्ष्यमाणरीत्या कर्त्रादेरपि लक्षणया अभिधानात् इति प्रतिज्ञातमर्थं निरूपयितुम् उपक्षिपति नन्विति। पूर्वं तावत् निरूपितं सत्यपि तिङः भावनावाचित्वे भावनायां शक्तिः स्वीक्रियते चेदपि वक्ष्यमाणरीत्या कर्त्रादेरपि लक्षणया अभिधानात् पूर्वं निरूपितमासीत्। वक्ष्यमाणरीत्या कर्त्रादेरपि लक्षणया अभिधानादिति पूर्वम् अंशः निरूपितः आसीत्। अतः तदादायैव तत्र एतत् उपपादयितुं शक्यते। वृत्त्या तादृशकारकप्रतिपादकत्वम् इत्यादि उपपादयितुं शक्यते। अतः इति पूर्वं यः प्रतिज्ञातः अर्थः सः इदानीं निरूप्यते, निरूपयितुम् उपक्षिपति नन्विति। इदं नाम नन्विदम् इत्यस्ति। इदम् इत्यस्य कर्तृकर्म अभिधान अनभिधानाभ्यां प्रथमा तृतीयादि व्यवस्था कथनं, व्यवस्था या सम्भाव्यते इति यत् कथनमस्ति तत् कर्तृकर्म अभिधान अनभिधानाभ्यां प्रथम, अभिधानेन प्रथम, अनभिधानेन तृतीयादि इत्येवं या व्यवस्था, तादृशव्यवस्था कथनं यद्भवता पूर्वं कृतं तत् तत्रैव प्रमाणं किम् इति, तत्रैव तु प्रमाणाभावः, तत्रैव नाम तल्लक्षकत्वे एव किञ्चित् प्रमाणं नास्ति, प्रमाणाभावः इति। तथा च ऋष्यनुभवसिद्ध अभिधान अनभिधान व्यवस्था त्वन्मतेऽपि न घटतेव इति भावः। इदं तु ऋष्याद्यनुभवसिद्धमस्ति। अभिहिते अनभिहिते कर्तृक लः कर्मणि च इत्यादि सूत्राद्यनुसारेण अभिधानं प्रथमप्रयोजकम् अनभिधानं द्वितीयादिप्रयोजकमिति तु ऋष्यनुभव सिद्धमस्ति, सिद्धा इयं व्यवस्था अस्ति। सा व्यवस्था यथा नैयायिकस्य न भवति इति मीमांसकेन आक्षिप्तं, मीमांसकस्यापि न भवति इति नैयायिकेन आक्षिप्यते इत्येवं। तन्मतेऽपि न घटते एव इत्येवम् इति। तत्र पुनः कीदृग्विधः इति, कीदृशी विधा यस्य सः, कीदृग्विधो नाम कीदृशी विधा, विधा नाम प्रकार, कीदृशी विधा यस्य सः कीदृग्विधः, कीदृशधर्मविशिष्टः इति तदर्थः। प्रश्नस्यैव धर्मविषयकप्रश्नस्यैव कीदृग्विधः इत्यनेन धर्मविषये प्रश्नः क्रियते, तदर्थं च धर्मज्ञानं पूर्वम् आवश्यकम्। प्रश्नस्यैव तत्र एतत् प्रश्नस्यैव प्रमाणत्वादिति तत्र कर्त्रादौ लक्षणाश्रयेण तत्र प्रश्नस्यैव तत्र प्रमाणत्वादिति तेषां मते स्यात्। सामान्यतः अत्र अन्यत्र ग्रन्थे तत्र इत्यस्ति, प्रश्नस्यैव तत्र प्रमाणत्वादित्यस्ति। तत्र प्रमाणत्वादिति वर्तते, प्रश्नस्यैव तत्र प्रमाणत्वात्। तत्र नाम किमिति अत्र निरुक्तं, कर्त्रादौ लक्षणाश्रयणे इत्येवं तदेव उपपादयति न हि इति। न हि धर्मज्ञानं विना धर्मविषयकप्रश्नः युज्यते इत्येवम्। न हि इत्यादि तदेव न हि इति। तथा च धर्मविशेषप्रश्नान्यथानुपपत्य, विशेषप्रश्नान्यथानुपपत्य धर्मिज्ञानम् आवश्यकम् इति भावः। धर्मविशेषप्रश्नः अत्र अस्ति, तदन्यथानुपपत्य अवश्यं धर्मिज्ञानं, विशेषज्ञानमिति न, धर्मिज्ञानं पूर्वम् आवश्यकं सामान्यरूपेण। एवं यजेत इत्युक्ते कः इति जायमानसंशयोऽपि तत्र प्रमाणम्।
इत्येवं। तादृशसंशयात् पूर्वं तादृशसंशयात् पूर्वम् अवश्यं धर्मिज्ञानसिद्ध्यर्थं कर्तृत्वविशिष्टकर्तृज्ञानं भवतीत्यस्य निर्विवादत्वात्। संशयात् पूर्वं कीदृग्विधः इति यः संशयः अस्ति ततः पूर्वम् अवश्यं धर्मिज्ञानसिद्ध्यर्थं धर्मिज्ञानमस्ति चेदेव तादृशप्रश्नो भवति। तादृशप्रश्नात् पूर्वमेव धर्मिज्ञानं सम्पादितं तर्हि धर्मिज्ञानसिद्ध्यर्थं कर्तृत्वविशिष्टकर्तृ ज्ञानम् अपेक्षते एव इत्येवं तत्र अंशे वादः एव नास्ति, विवादः एव नास्ति इत्येवं सर्वैः एतद् अङ्गीकर्तव्यम्। प्रकारविशेषप्रश्नं प्रति पूर्वं सामान्यतः ज्ञानम् अपेक्षते इत्येवम् अभिप्रायः। ननु अलमनेन प्रयासेन कृतिशक्तिवादिनः मम मते तत्प्रकारकचैत्राद्याश्रयविशेषकशाब्दबोधस्य स्वीकारेण धर्मज्ञानस्य सुलभत्वात् इति पर्यनुयुञ्जानं नैयायिकं प्रत्याह न हि धर्मज्ञानं तन्मते सम्भवति। एतावता धर्मज्ञानं अपेक्षते धर्मज्ञानम् अपेक्षते इति भवता निरूप्यते। मया तु तत्र तादृश कृतौ एव शक्तिः स्वीक्रियते आख्यातस्य, सा च कृतिः प्रकारविधयैव भासमाना भवति। अतः तदनुरोधेन आश्रये कश्चन स्वीक्रियते एव। मयापि धर्मज्ञानं तत्र उपपादयितुं शक्यते, लक्षण इत्याद्यपेक्षा का इति। कृतिशक्तिवादिनः मम मते नैयायिकमते तत्प्रकारकचैत्राद्याश्रयविशेषकशाब्दबोधस्य स्वीकारेण पचति इत्यस्मात् किं स्वीक्रियते? तत्प्रकारक कृतिप्रकारक चैत्राद्याश्रयविशेषकशाब्दबोधः स्वीक्रियते। तदन्यथा तादृशबोधजनने आख्यातस्य सामर्थ्यमस्ति। तत्र प्रथमान्तं किञ्चित् नास्ति चेत् अध्याहृत्य अस्माभिरुच्यते। अतः धर्मज्ञानं मया सुलभते उपपादयितुं शक्यते इति यदि पर्यनयोगः आक्षेपादिकं पूर्वोक्तांशे अन्यथा करणमुच्यते नैयायिकेन पर्यनयोगः यदि क्रियते तर्हि तत्र एतत् उच्यते न हि धर्मज्ञानं तन्मते सम्भवति इति। असम्भवमेव दर्शयति पचति पदात् इति। पचति पदात् पाकप्रकारक अनुकूलता संसर्गक इत्यादि पचति पदात् इत्यादि उक्तम्। चैत्रादिपदान्तरं विना प्रयुज्यमानात् तत्पदात् इत्येवं। पचति पदात् इत्यस्य चैत्रादिपदसमभिव्याहारो नास्त्येव। तत्काले प्रयुज्यमानं यत् पचति पदं तस्मात् पाकप्रकारक क्वचिद्धात्वर्थः पाकः कृतिः आख्यातार्थः तावन्मात्रमेव अस्ति। प्रकृत्यर्थः पाकः प्रत्ययार्थे कृतो प्रकारः अनुकूलत्वं च तत्र संसर्गः इत्येवं। पाकः कृतो अनुकूलतासंसर्गेण अन्वयति। तथा च पाकानुकूला कृतिरिति बोधः तावन्मात्रम्। बोधस्यैव जननादिति इत्यत्र एव शब्दः अस्ति। एव शब्देन धर्म्यलाभः सूचितः। तावन्मात्रमेव पाकानुकूलकृतिः इत्येतावन्मात्रमेव बुध्यते, कृत्याश्रयस्तु न बुध्यते, धर्मी न लभ्यते इत्येवं। जननादिति तथा च धर्मज्ञानं तव मते न सम्भवत्येव इति भाव। पाकानुकूलकृतिः इत्येव बुध्यते, धर्मज्ञानं तु नास्ति। ननु न वयं कृतेः मुख्यविशेषत्वम् अभ्युपेमः। प्रकृत्यर्थापेक्षया प्रधानस्यापि कृतेः प्रधानस्य इति वा प्रधानायाः अस्तु प्रथमान्तार्थे प्रकारत्वम् अङ्गीकुर्मः। अतः धर्मज्ञानं सम्भवत्येव इत्यत आह प्रथमान्तेति। कृतेः मुख्यविशेषत्वमिति नैयायिकानाम् अभिप्रेतं न वयं नैयायिकाः कृतेः मुख्यविशेषत्वम् अभ्युपेमः, नैव स्वीक्रियते अस्माभिः। प्रकृत्यर्थापेक्षया प्रधानभूता या कृतिः सा यद्यपि प्रकृत्यर्थापेक्ष प्रधानभूता अस्ति, अत्र इदं द्रष्टव्यम्। प्रधानभूतायाः कृतेः प्रथमान्तार्थे प्रकारत्वम् अङ्गीक्रियते। अतः कृतिप्रकारकबोधः एव अस्ति सर्वत्र। अतः धर्मज्ञानं सम्भवत्येव। कृतिप्रकारक आश्रयविशेषकबोधः आख्यातपदमस्ति चेत् भवति। अतः धर्मज्ञानम् अवश्यं तत्र वक्तुं शक्यते एव इत्येवं प्रथमान्ते इति। अशक्यत्वात् जनयितुम् अशक्य प्रथमान्तपदजन्योपस्थितिरूप कारणाभावेन कृतिप्रकारक आश्रयविशेषकबोधस्य जनयितुम् अशक्यत्वात् आख्यातार्थकृतिप्रकारकबोधं प्रति प्रथमान्तपदजन्योपस्थितेः त्वया कारणत्वाभ्युपगमेन कारणाभावेन तद्बोधो
जनयितुम् अशक्यः इति भव आख्यातार्थः प्रकारविदना भासते आश्रयः विशेषविदना भासते इति यदि भवता उच्यते तादृशबोधं प्रति प्रथमान्तपदजन्योपस्थितेः कारणत्वं भवता स्वीकर्तव्यं स्वीक्रियते च त्वया कारणत्व अभ्युपगमेन तादृशकारणमेव अत्र नास्ति पचति इत्येतावन्मात्रप्रयोगे नास्ति इति कृत्वा तत्र किं न स्यात् तादृशबोधः एव न स्यात् कृतिप्रकारक आश्रयविशेषकबोधो भवति अस्मिन् स्थले इति तु भवता वक्तुं नैव शक्यते अस्तु नैयायिकमते धर्मिज्ञानम् आख्यातार्थकृतिप्रकारकबोधोपपादनेऽपि न सम्भवति इति प्रतिपादयति आख्यातार्थकृतिप्रकारक आख्यातार्थक इति न आख्यातार्थ कृतिप्रकारकबोधः जायते आख्यातार्थकृतिप्रकारक आश्रयविशेषकबोधः इत्यादि तु भवितुं नार्हति इति पूर्वं निरूपितम् इदानीम् आख्यातार्थकृतिप्रकारकबोधः इत्यपि न भवति इति न सम्भवति इति प्रतिपादयति यद्यपि ज्ञानत्वेनापि आख्यातपदज्ञानत्वेनापि कारणता इति प्रथमान्तपदज्ञानाभावेऽपि आख्यातार्थकृतिप्रकारकबोधः सेत्स्यति इत्याशयः आख्यातकृतिप्रकारकबोधं प्रति आख्यातपदज्ञानत्वेन कारणता इत्येवं तर्हि तत्र अनेन किम् उच्यते पूर्वं यत् दूषणमुक्तं तत्र प्रथमान्त पदजन्योपस्थितेः कारणतया तादृश उपस्थितिर्नास्ति इत्यादिकं पूर्वं निरूपितं तद्वारणार्थं विसङ्कोचः कृतः कृतिप्रकारकबोधः तावन्मात्रम् इत्येवम् अतः तत्र प्रथमान्तपदज्ञानं नास्ति चेदपि आख्यातेन आख्यातार्थकृतिप्रकारकबोधः भवितुमर्हति इत्यभिप्रायेण इयं शङ्का यद्यपि तत् कार्यतावच्छेदकं कृतिप्रकारकबोधत्वम् उत तत्प्रकारक आश्रयविशेषकबोधत्वम् इति विकल्प्य आद्यं दोषे भवता यदुक्तम् आख्यातपदज्ञानत्वेन कारणत इति आख्यातपदज्ञानं कारणं तन्निरूपितकार्यतावच्छेदकं किम् कृतिप्रकारकबोधत्वमित्येतावन्मात्रं वा अथवा कृतिप्रकारक आश्रयविशेषकबोधत्वमिति वा इति विकल्पः तत्र प्रथमतः दोष्यते यदि कृतिप्रकारकबोधत्वम् इति इत्यत्र प्रथमस्य अंशस्य दूषणमस्ति द्वितीयं दूषयति यदि तु कृतिप्रकारक आश्रयविशेषकबोधत्वम् इत्येवं तत्र दूषणमिदानीमेव दृष्टं यदि कृतिप्रकारकबोधत्वं तदा एवं स्यात् यदि तु कृतिप्रकारक आश्रयविशेषकबोधत्वं तदापि एवं स्यादित्येवं रीत्या अंशद्वयं तत्र उभयमपि दूषितम् तदभावेन अभावः सुलभः इत्यस्ति तदभावेन नाम प्रथमान्तपदजन्योपस्थितेरभावेन अतः उभयथापि पक्षे भवता धर्मिज्ञानम् उपपादयितुं न शक्यते एवं नैयायिकमते धर्मिज्ञान असम्भवं प्रदर्श्य प्रकृतमाह अत इति अतः अवश्यम् इत्येवं पङ्क्तिः आरब्धा अस्ति त्वन्मते तदसम्भवादेव इत्यर्थः अतः नाम भवन्मते तादृशधर्मिज्ञान असम्भवात् प्रश्नोपपादकेति प्रश्नोपपादकार्थम् अपि धर्मिज्ञानम् अपेक्षते कीदृग्विध इति प्रश्नोपपादकं यद् धर्मिज्ञानं तदर्थं तादृशधर्मिज्ञानार्थं पूर्वं एतत् आख्यातस्य तथा आख्यातेन तादृशपदं बुध्यते इति एवं वक्तुं शक्यते एवं कः इति संशयोपपादनार्थं च आश्रयज्ञानम् आवश्यकम् इत्येवं प्रथमान्तपदेति चैत्रादिपदान्तरप्रयोगाभावे अपि केवल पचादिप्रयोगेऽपि तदर्थम् इत्येवं पच त्वं पच इति चैत्र इत्यादिपदप्रयोगाभावे प्रथमान्तपद पचति इत्यादिपदप्रयोगेऽपि तद्बुध्यते आश्रयज्ञानं वाच्यं प्रथमान्तपद अध्याहारं विनैव तद्भवति आश्रयज्ञानं वाच्यं पचति इत्यतः पाककर्तृबोधं विना नैतद् उभयम् उपपादयितुं शक्यते इति भावः उभयं नाम प्रश्नोपपादनम् एवञ्च तत्र अध्याहारादि प्रथमान्तपद अध्याहारादि इत्येवम् एतदुभयमपि उपपादयितुं न शक्यते सूत्रानुसारेण अख्यातस्य कर्तृलक्षकत्वम् तच्च शाब्दं मानसं स्मरणं वा इति विप्रतिपत्तिः पूर्वं तावत् आश्रयज्ञानम् आवश्यकमिति यदुक्तं तद् आश्रयज्ञानं शाब्दं मानसं स्मरणं वा इति विप्रतिपत्तिरस्ति
शाब्दमपि भवितुमर्हति, मानसमपि भवितुमर्हति, स्मरणमपि भवितुम् एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकमिति रीत्या स्मरणमपि भवितुमर्हति। तत्र लः कर्मणि च भावे च अकर्मकेभ्यः इत्यनुशासनबलात् शाब्दमेव साक्षात् सिद्धान्तः एव उक्तः। लः कर्मणि च भावे च अकर्मकेभ्यः इति पाणिनीयसूत्रानुरोधेन लकारस्य कर्मणि भावे इव कर्तरि अपि अनुशासनात् वृत्तिः प्रदर्शिता अस्ति। अतः तादृशसूत्रानुसारेण कर्तरिपि वृत्तिः अपेक्षते। मुख्यावृत्तिस्तु कृतौ भवति शक्तिवृत्तिः, अतः अत्र लक्षणाख्या वृत्तिर्भवतु इत्यम् अभिप्रायेण आश्रयज्ञानं शाब्दमित्येव वक्तुमुचितम् इति। तत्र कर्तुः निर्देशः एव नास्ति, कथं तर्हि भवता कर्तरिशक्तिः इत्युच्यते? अत्र कर्मणि भावे इत्येव अस्ति इति चेत् तत्र चकारात् कर्तरिकृत् इति सूत्रीयस्य कर्तरि इत्यस्य अनुकर्षणात् कर्तरि अपि लकारलाभः। अत्र चकारः अस्ति, लः कर्मणि च भावे च अकर्मकेभ्यः इत्यत्र चकारः अस्ति। तादृशचकारानुरोधेन कर्तरिकृत् इति सूत्रीयस्य, कर्तरिकृत् इत्यस्मात् सूत्रात् कर्तरि इत्यस्य अनुषङ्गः क्रियते, अनुकर्षणं क्रियते इति कर्तरि अपि लकारलाभः। अतः कर्तरि बोध्येपि लकारः तत्र सम्पादयितुं शक्यते इत्यभिप्रायः। इदं हि न लकारस्य कर्त्रादौ शक्तिरित्येवं परं पदार्थे वृत्तौ च तात्पर्यकल्पने गौरवान्। ननु एवं तर्हि सूत्रमस्ति चेत् शक्तिः इत्येव स्यात्। तथा सति मीमांसकानां ऋतौ शक्तिः इति न सिध्येत्। किमर्थं तत्र एतत् सूत्रानुरोधेन कर्तरि एव शक्तिः स्यात् इति चेत् तत्र उच्यते इदं हि लकारस्य कर्त्रादौ शक्तिः इत्येवं परं कर्त्रादौ लकारस्य शक्तिरस्ति इत्येतत्परं न, पदार्थे वृत्तौ च तात्पर्यकल्पने गौरवात् कर्तृरूप अर्थबोधकत्वमपि स्वीकार्यम्। अनन्तरं शक्तिवृत्त्येव बुध्यते इत्यप्यंशः स्वीकार्यः। अतः अस्य सूत्रस्य पदार्थेऽपि तात्पर्यं वृत्तौ अपि तात्पर्यम् इति यदि स्वीक्रियते तर्हि गौरवमस्ति। अतः शक्तिः एतत् परं न इति उच्यते। उभयविषयकत्वे सूत्रस्य नाम उभयमपि एकेन सूत्रेण विवक्षणीयम् इति चेत् तत्र गौरवं भवति। अतः तत्र शक्तिः एतत् परं न। यदि तु फलमुखगौरवं न दोषाय इत्युच्यते, फलमुखगौरवं न दोषाय इत्यस्य वैयाकरणैः तथा वाक्यभेदादिकं न स्वीक्रियते। उद्देशानेकत्वम् इत्यादि किञ्चिन्नास्ति। एकस्मिन् सूत्रे अनेकानि तत्र विधेयभूतानि एतद् भवन्ति, उद्देशानेकत्वमपि तत्र तैः स्वीक्रियते। एकस्मिन् सूत्रे अनेकं किञ्चित् विधीयते इत्यादिकमपि अस्ति। अतः तेषां दृष्ट्या वाक्यभेदः इत्यादिकं नास्ति। अतः पदार्थे वृत्तौ उभयम् एकेनैव कल्प्यते चेत् गौरवलक्षणवाक्यभेदो वा सः दोषः आपादयितुं न शक्यते वैदिकस्थले एव तत्। यतः एवं रीत्या तत्र उभयमपि एकेनैव यथा अन्यत्र विवक्ष्यते, अन्यत्र नाम अन्यस्मिन् सूत्रे एकेनैव सूत्रेण अनेकं किञ्चित् विधीयते, तत्रापि विधानं भवतु, फलमुखं दोषाय नास्ति। अन्यत्र सर्वत्र अनेकेषु अंशेषु तात्पर्यं कल्प्यते एव पाणिन्याचार्याणां, तत्रापि कल्प्यताम् इति चेत् तत्र उच्यते, अत्र एवं यदि उच्यते तर्हि कर्तरिशक्तिः स्यात्। कर्तरिशक्तिः यदि स्वीक्रियते
कृतिः शक्यताविच्छेदिका स्यात् तथा सति शक्यतावच्छेदककृतेर्भेदेन शक्तिभेदात् अनेकशक्तिकल्पना प्रसक्तिरस्ति इति। अतः लाघवात् कृतौ यदि शक्तिः स्वीक्रियते विवरणाद्यनुसारेण निरुक्तवचनानुसारेण च भावप्रधानमाख्यातमित्यादि यदि शक्तिः स्वीक्रियते तथा सति कृतित्वं शक्यतावच्छेदकं भवति कृतित्वं जातिरिति कृत्वा शक्यतावच्छेदकभेदो नास्ति इति कृत्वा शक्तिभेदः न भवति लाघवेन कृतौ शक्तौ अवधारिताजां तदनुशासनस्य निरूढलक्षणैव व्याख्येयत्वाच्च अतः सामान्यतः लाघवेन आख्यातस्य कृतौ एव शक्तिरवधार्यत लाघवं कथमिति इदानीं निरूपितं कृतित्वं शक्यतावच्छेदकं भवति चेत् लाघवमस्ति जातिः इत्यादि अनुसारेण अतः कृतौ शक्तिः इत्येवं निश्चितमस्ति चेत् इदं यदनुशासनमस्ति तत् निरूढलक्षणयापि नेतुं शक्यते अतः निरूढलक्षणे एव व्याख्येयत्वाच्च अन्यथा गौरवमस्ति अतः शाब्दत्वम् एतावता व्यवस्थापितम् आश्रयज्ञानस्य शाब्दत्वं व्यवस्थापितम् इदानीं मानसं वा आश्रयज्ञानं मानसं वा स्मरणं वा भवति चेत् का अनुपपत्तिः इत्येवं रूपेण वार्यते कर्तुर्मानसत्वे तत्र संख्यान्वये अनुपपत्तेः यदि कर्ता मानसबोधविषयः तर्हि तत्र तिङुपात्त एकत्वसंख्यायाः अन्वयः कथं पचति इत्यस्मात् वाक्यात् एकत्वं तावत् प्रतीयते इत्यविवादमेव तर्हि तस्य एकत्वस्य शब्देन उपात्तस्य एकत्वस्य मानसबोधे गृह्यमाणेन सह अन्वयः इति तु वक्तुं न शक्यते न हि शाब्दः अशाब्देनान्वेति इति नियमः अस्ति अतः कर्तुः यदि शाब्दत्वं नास्ति एकत्वसंख्यायाः अन्वयो न भवति अत्र प्रथमान्तार्थे अन्वेति किल इति न पृष्ट इति वक्तुं शक्यते परन्तु अत्र स्थितिः कीदृशी अस्ति पचति इत्येतावन्मात्रश्रवणम् इति पूर्वं निरूपितम् अन्यत् किमपि न पचति इत्येतावन्मात्रम् इत्युक्ते उच्यते चेत् कीदृग्विधः इति प्रश्नो भवति इति पूर्वं यदुक्तं तदनुसारेण प्रथमान्तमेव अत्र किञ्चित् नास्ति येन प्रथमान्तार्थे अन्वेति अतः संख्यायाः अन्वयः उपपादयितुं शक्यते इत्यादिकमपि तत्र वक्तुं न शक्यते अतः अत्र विशेषतः कर्तुरुपादानं न वर्तते कर्तुः शाब्दत्वादिकमपि तत्र प्रथमान्तमपि किञ्चित् नास्ति इति कर्तुर्मानसत्वे तत्र संख्यान्वय अतः कर्ता अवश्यं पदेन बुध्यते इति वक्तव्यं भवति संख्यान्वयः तत्र मानस उपात्तस्थले संख्या इति वक्तुं न शक्यते प्रथमान्तार्थे इत्यपि वक्तुं न शक्यते किञ्चित् तथा नास्त्येव इति पुनः पचति इत्येतावन्मात्रश्रवणे कर्तरि एकत्वसंशयापत्तेश्च इदम् ईषत् अन्यथा यत्त्वमपि शक्यते कथमिति चेत् पूर्वं तावत् तत्र नैयायिकैः एकत्वं द्विवारं भासते तत्र प्रथमान्तेनापि एकत्वं भासते तिङन्तेनाप्येकत्वं भासते तत्र मीमांसकैः एवम् उक्तं वस्तुतस्तु इति अग्रे गत्वा अग्रे वस्तुतस्तु पक्षात् पूर्वं क्षन्तव्यः वस्तुतस्तु पक्षात् पूर्वं यदि कस्यचित् एकस्य साधुत्वार्थकत्वं वक्तव्यं तर्हि विप्रकृष्ट
विलम्बोपस्थित आख्यातोपात्त एकत्वसङ्ख्यायाः एव साधुत्वमुचितम्। समानपदोपात्त सुबुपात्त प्रथमाविभक्तिपात्त एकत्वसङ्ख्यायाः साधुत्वार्थकत्वमिति मास्तु इत्यंशः निरूपितः। तर्हि इदं किमर्थमागतमासीत् चेत् यत्र सङ्ख्यान्वयः तत्र भावनान्वयः इति निरूप्यमाणमासीत्। सङ्ख्यायाः अन्वयः एव तत्र नास्ति, प्रथमान्तार्थे नास्ति इत्येवं कथनार्थमेवम् उक्तमासीत्। तर्हि मीमांसकेन पूर्वं किं निरूपितं? तिङुपात्तसङ्ख्यायाः साधुत्वार्थकत्वं भवतु इति परमते दूषणं दत्तं। तर्हि तत्र सङ्ख्यान्वय अनुपपत्तेः इति इदानीं भवान् कथं वक्तुं प्रभवति? संख्या साधुत्वार्थके इति भवतैव पूर्वं मम मते आक्षेपः कृतः। तर्हि सङ्ख्यायाः अन्वयानुपपत्तेः इत्यादि भवता वक्तुं न शक्यते। संख्या तत्र साधुत्वार्थः अस्ति इति यदि उच्यते अग्रे क्वचिदेतावन्मात्रश्रवणे कर्तरि एकत्वसंशयापत्तेश्च। यदि भवता तथा साधुत्वार्थकत्वं वा अङ्गीक्रियते अथवा कर्तरि अन्वयः एव यदि न स्वीक्रियते, कर्तरि अन्वयो नास्ति इत्यादिकमुच्यते, तर्हि पचतीत्येतावन्मात्रश्रवणमस्ति, तत्र कर्तरि एकत्वसंशयापत्तेश्च। साधुत्वार्थकत्वपक्षे एकत्वं नैव भासते इति वक्तव्यम्। एकत्वं यदि नैव भासते तर्हि पचति इत्येतद्वाक्यश्रवणादनन्तरं कियन्तः इति तु प्रश्नः नोदेति। किमर्थम्? एकत्वे संशयः न भवति। किमर्थं? तत्र पचति इत्यनेन स्पष्टं ज्ञातमस्ति एकः इति। पचन्तीति यदि उक्तं चेत् कियन्तः इति तु प्रश्नः भवितुमर्हति, परन्तु पचति इत्युक्तं चेत् तत्र न भवति। एकत्वं तत्र निश्चितमेव अस्ति। अतः कर्तरि एकत्वस्य संशयः एव स्यात्। वस्तुतः संशयो न भवति, एकत्व गृहीतमस्ति इति वृत्तं, परन्तु तत्र एकत्वस्य संशयः एव स्यात्। अतः तिङुपात्तसङ्ख्यायाः साधुत्वार्थकत्वम् इत्यंशः भवता न निरूपणीयः। साधुत्वार्थकत्वे एवं श्रमः अस्ति इत्येव। पचतीत्येतावन्मात्रश्रवणे कर्तरि एकत्वसंशयापत्तेश्च। पचतीति पाचकः इत्येवं कृदर्थविवरणाच्च। पचतीति पाचकः। अत्र अन्यत् तृतीयं दूषणमुच्यते। पूर्वम् उपपादनमेवमासीत्। पचतीत्येतावन्मात्रश्रवणे कर्तरि एकत्वसंशयापत्। इदमित्थं संशयः कस्यापि न भवति, एकत्वसंशयः कस्यापि न भवति, परन्तु अत्र इदमित्थम् इति यदि गृहीतं, परन्तु इति न, इदमित्थम् इति यदि गृहीतं तर्हि तद्विरुद्धकोटिकसंशयः अथवा तद्विरुद्ध कोटिकभ्रम नाम अन्यथा निश्चयो वा न भवति। तद्विरुद्धकोटिकज्ञानसामान्यं प्रतिबध्यते। तर्हि कर्तरि एकत्वं पूर्वं ज्ञातं चेत् अत्र एकत्वसंशयः कदाचिदपि न भवति। पचति इत्येतत् श्रवणादनन्तरं तत् कथं किमर्थम् इति वक्तव्यं? पूर्वम् एकत्वं यदि गृहीतं चेत् एकत्वसंशयो न भवति इति वक्तव्यम्। एकत्वं यदि गृहीतं चेत् एकत्वाभावविषयकः यः संशयः, एकत्वमस्ति वा न वा इत्येवम्, एकत्वसंशयो नाम नियमेन एकत्वाभावोऽपि तत्र प्रविष्टः, तादृशस्य संशयस्य इदानीम् अवकाशो नास्ति। पूर्वमेकत्वं गृहीतमस्ति इत्येवं वक्तुं शक्यते। अतः संशयः कदाचिदपि न भवति चेत् प्रतिबन्धार्थं नाम एकत्वं तत्र गृहीतमिति वक्तव्यम्। तथा सति संशयः उपपादयितुं न शक्यते। अतः एकत्वं तावत् तत्र अस्त्येव, बुध्यते एव इत्येवम् अभिप्रायः। शब्देनैव बुध्यते इति वक्तव्यम्। अग्रे पुनः दूषणान्तरम् उक्तं पचतीति पाचकः इत्येवं कृदर्थविवरणाच्च। यदि एकत्वसंशयः न भवति इत्येकम् उक्तं तद् एवं समर्थयामः। एकत्वस्य आख्यातेन उपात्तस्य एकत्वस्य सामानाधिकरण्यसम्बन्धेन अत्र को अन्वयः स्वीक्रियते? कृतौ अन्वयः स्वीक्रियते इति कृत्वा सामानाधिकरण्यघटकत्वेन कर्तुः तत्र उपादानमस्ति इति कृत्वा
एकत्वसंशयस्य अवकाशो नास्ति इति वक्तुं शक्यते। पूर्वोक्तं दूषणं वारयितुं शक्यते। समानाधिकरण्यसम्बन्धेन एकत्वस्य कृतौ अन्वयः भवतु अस्मिन्। अथवा पचतीत्येतावन्मात्रमुक्तमित्युक्तं सत्यं, तथापि तत्रापि मया अध्याहारः कर्तुं शक्यते। कश्चित् इत्येवं कश्चित् इत्येवम् अध्याहारं कृत्वा आख्यातस्य तादृश अध्याहारते कश्चित् पदार्थे अन्वयं स्वीकृत्य तत्र पुनः प्रथमान्तार्थः लब्धः अस्ति इति कृत्वा आख्यातोपात्ताया सङ्ख्या जाता, तस्मिन् कर्तरि अन्वयः अस्माभिः स्वीक्रियते। अतः तत्र एकत्वस्य अन्वयः स्पष्टतया वक्तुं शक्यते। अतः कर्तरि एकत्वमन्वेति इति कर्तरि शक्तिः कर्तरि लक्षण इत्याद्यपेक्षा नास्ति। प्रथमान्तमध्याहृत्य कश्चित् इत्येवं प्रथमान्तमध्याहृत्य अध्याहृतपदार्थे एकत्वस्य अन्वयान्यथानुपपत्त्या कर्तरि एकत्वस्य संशयो न भवति इति अपि वक्तुं शक्यते। अध्याहारः इति भवता नेष्यते, झटिति एकत्वनिर्णयो भवति अध्याहारात् पूर्वमित्येव यद्दृश्यते, यतोहि पूर्वं तथा निरूपितम् अध्याहारार्थ आश्रयज्ञानमपेक्षते। तादृश आश्रयज्ञानं कथं जातम् इत्यादिकम् उक्तम्। तथा उच्यते चेदपि एकत्वस्य सामानाधिकरण्यसम्बन्धेनैव तत्र कृतौ अन्वयः भवतु। तथा सति तत्र कृतित्वम् एतत् कृतित्वमिति न सामानाधिकरण्ये घटकत्वेन कर्ता तत्र ज्ञातः एव अस्ति इति कृत्वा एकत्वसंशयेन एकत्वाधिकरणवृत्तिः कृतिः इत्येवम्। एकत्वाधिकरणवृत्तिः कृतिः इति यदि उच्यते सामानाधिकरण्यसम्बन्धः, तर्हि एकत्वाधिकरणः कर्ता अधिकरणः कर्ता इति न अधिकरणीभूतः कर्ता इति यदि ज्ञानमस्ति तर्हि एकत्वसंशयः नोदेति इत्यपि वक्तुं शक्यते। अतः अग्रिमं दूषणमुक्तं पचतीति पाचकः इत्येवं कृतार्थविवरणाच्च। पाचकः इति शब्दस्य विवरणकाले पचति इत्येवं विवरणं क्रियते। पाचकः इति कृतः विवरणं कृदन्तस्य विवरणं कर्तव्यं तत्काले आख्यातेन क्रियते। पाचकः इत्यस्य पचति। यदि पचति इत्यनेन कर्तृबोधः एव नास्ति तर्हि कर्त्रार्थक कृदन्तस्य कृत्प्रत्ययः यः अस्ति तदन्तस्य शब्दस्य विवरणं पचति इत्यनेन कथं वा कर्तुं शक्यते? एतत् पचति इति अत्र विवरणं नाम तत् समानार्थबोधक पदान्तरेण तदर्थकथनम् इत्येवम्। पाचकः इत्यस्मिन् स्थले पच धातुः एवं च नुल् प्रत्ययः। पच धातोरर्थः स्पष्टः एव, नुल् प्रत्ययस्य कर्ता इत्यर्थः। तर्हि पचति अत्र पाचकः इत्यस्य विवरणं तत् समानार्थकपदान्तरेण तत् समानार्थकं पच धातुः यः अर्थः स एव अर्थः अत्रापि अस्ति, पच धातुः इत्येव अस्ति। अनन्तरं णुल् प्रत्ययः तस्य कर्ता इत्यर्थः। सेव अर्थः यदि ति इत्यस्यापि यदि स्यात् तत् समानार्थकबोधकपदान्तरेण एकं पदं धातुः स एव अस्ति, अपरः तत्र भिन्नः जातः। अत्र णुल् प्रत्ययः अस्ति, अत्र विभक्तिः तिङ्विभक्तिरस्ति। तत् समान अर्थबोधकपदान्तरेण तर्हि आख्यातस्यापि कर्ता इत्यर्थः लभ्यते। तदर्थकथनं नुल् प्रत्ययस्य अर्थः पचतीति विग्रहे अस्माभिः कार्यते इति कृत्वा नुल् प्रत्ययस्य कर्त्रार्थकत्वे तद् तादृशविवरणार्थम् उपयुज्यमान आख्यातस्यापि कर्त्रार्थकत्वम् अवश्यं स्वीकार्यमेव, अन्यथा तत्र विवरणमित्येव न घटते इत्येवम्। अतः पचतीति पाचकः इत्येवं कृदर्थविवरणाच्च। अतः आश्रयज्ञानस्य शाब्दत्वमेव मानसत्वं तु वक्तुं न शक्यते, एवं तत्र अनुपपत्तिरस्ति। तस्मात् शाब्दत्वमित्येव वक्तव्यं। स्मरणमित्युच्यते चेदपि अयमेव श्रमः भवति, सङ्ख्यान्वयः न भवति, एकत्वसंशयश्च स्यात्। किञ्च एतादृशविवरणानुरोधेन कर्तृबोधः अस्ति
इत्यवश्यम् अङ्गीकार्य बोधश्च वृत्त्या बोधः अन्यथा न वृत्त्या एव बुध्यते इति वक्तव्यम्। अतः अस्माभिर्लक्षणः स्वीक्रियते। अतः आश्रयज्ञानस्य शाब्दत्वमेव इत्येवं तत्र मूले अस्माभिः दृष्टं। तदुत्तरकाले तत्र व्याख्यानम् एवम् आश्रयज्ञानस्य आवश्यकत्वम् उपपाद्य तत् लक्षणाधीनम् इति निरूपयितुम् उपक्रमते तच्चेति। आश्रयज्ञानं पूर्वं प्रसादितं लक्षणानुरोधेन आश्रयज्ञानं तत्र लक्षणाधीनम् अनुरोधेन इति न लक्षण अधीनं कर्तरि लक्षणः स्वीक्रियते इति यावत्। तच्च आश्रयज्ञानं चेत्यर्थः। तत्र विप्रतिपत्तिविषयाणां मध्ये तत्र लः कर्मणि इति लः कर्मणि चेति लः इत्यत्र उच्चारणार्थक अकारेण जातावेकवचनं लकाराः इत्यर्थः। लः इति प्रथमान्त एकवचनमस्ति न तु षष्ठ। तत्र लट् इत्यादिकम् इति स्वीक्रियते। अकारः हलन्त्यमित्यनेन इत्संज्ञकः भवति। अकारः उपदेशेजनुनासिकः इत्यनेन इत्संज्ञको भवति। ल इत्येव अवशिष्यते। तस्य षष्ठ्यन्तं रूपमपि लः इत्येव भवति। अतः अत्र लः इति षष्ठ्यन्तम् इति चेन्न प्रथमान्तं। तर्हि अकारः मध्ये कथमागतः? ल इत्येव अस्ति किल इति चेत् उच्चारणार्थकः अकारः अस्ति। अतः अत्र जातौ एकवचनं स्वीक्रियते। बहुवचनं लः इत्यादिकमपि नास्ति। षष्ठी एकवचनम् इत्यपि नास्ति। जातावेकवचनं लकाराः इत्यर्थः। ननु सूत्रे कर्मणि इत्युपादानात् तस्य शाब्दत्वेपि तत्र कर्तरि इत्यस्य अभावात् कथं तद्बलेन तस्य शाब्दत्वम् इत्यतः अत्रेति। लः कर्मणि इति सूत्रे इत्यर्थः। सूत्रे कर्मणि भावे इत्यस्ति। अतः कर्मणः शाब्दत्वं भवता कथञ्चित् सम्पादयितुं शक्यते सूत्रानुरोधेन। कर्तुः निर्देशः एव नास्ति। भवता तु कर्तुः बोधः भवति इत्यस्मिन् स्थले इदं सूत्रम् उदाहृतं। सूत्रे तु कर्तुर्निर्देशः एव नास्ति। तर्हि कर्तुः शाब्दत्वं न साधयितुं शक्यते इत्येवम्। अत्र नाम लः कर्मणि इति सूत्रे इति कर्तरिकृत इत्यस्माद् अनुवृत्तिरस्ति इति कर्तरिकृदिति कर्तृर्थे कृत्प्रत्ययः स्यादिति तत्सूत्रार्थः कर्तरिकृदिति। पाचकः पक्ता कुम्भकारः इत्यादीनि उदाहरणानि इत्यादीनि उदाहरणम् इति एकवचनं बहुवचनमस्ति। अस्तु। अनुकर्षणात् अनुवृत्तेः पूर्वस्मात् सूत्रात् अनुवृत्तिरस्ति। तथा च लः कर्मणि च इत्यत्र वाक्यद्वयं भवति। आद्यं सकर्मकधातुविषयकं लकाराः सकर्मकेभ्यः कर्मणि कर्तरि च स्युः इति। द्वितीयम् अकर्मकधातुविषयकम् अकर्मकेभ्यः लकाराः अकर्मकेभ्यः भावे कर्तरि च स्युः। तेन सकर्मकेभ्यः न भावे लकाराः अकर्मकेभ्यः न कर्मणि लकारलाभः इति एतदनुशासनबलात् कर्तृकर्मज्ञानं शाब्दमेव इति भावः। अनुकर्षणादिसहिततया सूत्रार्थः द्वेधा वर्ण्यते वाक्यद्वयं सम्पाद्य। सकर्मकधातुविषयकत्वेन लकाराः सकर्मकेभ्यः कर्मणि कर्तरि च स्युः। सकर्मकधातुश्चेत् कर्म भवत्येव। अतः कर्मण्यपि प्रयोगः भवितुमर्हति कर्तरि अपि लकारः भवितुमर्हति इत्येवं। प्रयोगः इति न लकारः।
द्वितीयम् अकर्मकधातुविषयकम्। अकर्मक इत्यनेनैव ज्ञायते तत्र कर्मणि नाम कर्मार्थकः लकारः भवितुं नार्हति, कर्मणः अत्यन्तम् असत्त्वात्, अभावात् तत्र। अतः तत्र भावे कर्तरि च स्युः इत्येवं। भावे लकारः भवितुमर्हति, कर्तरि च लकारः भवितुमर्हति इत्येवं। तेन सकर्मकेभ्यः न भावे लकारे, कर्मणि कर्तरि चेत् भावे नास्ति। अकर्मकेभ्यः न कर्मणि लकारः, कर्मणः तत्र अत्यन्तम् असत्त्वात् इति। एतदनुशासनबलात् कर्तृकर्मज्ञानं, कर्ता वा भवतु कर्म वा भवतु, अनयोः यत् ज्ञानमस्ति तत् शाब्दमेव इति वक्तुं शक्यते। अन्यन्विधम् अनुशासनं भवतः प्रतिकूलं, तस्य कर्तृकर्मणोः लकारस्य शक्तिग्राहकत्वात् आख्यातस्य कर्तृकर्मणोर्लक्षण इति भवतः सिद्धान्तात् इदं हेति। निरुक्तं लःकर्मणि च इत्यादि पाणिनीयम् अनुशासनम् इत्यर्थः। इदं हि लाक्षणिकानुशासनपरमित्येवम् अस्ति। ननु इदम् तस्य अवतरणिका, ननु इदम् अनुशासनं भवतः प्रतिकूलं, मीमांसकस्य इदम् अनुशासनं यत् प्रदर्शितं शाब्दत्वसिद्ध्यर्थं तद् भवतः प्रतिकूलं भवति, अनुकूलं नास्ति। किमर्थं? तस्य कर्तृकर्मणोः लकारस्य शक्तिग्राहकत्वात्, तस्य नाम सूत्रस्य शक्तिग्राहकत्वमस्ति। तस्य कस्मिन् अंशे? लकारस्य कर्तृकर्मांशे, लकारस्य कर्तृकर्मांशे शक्तिग्राहकमिदं सूत्रम्। अतः भवतां तु तत्र शक्तिर्नेष्यते, लक्षणे इष्यते, कृतौ एव शक्तिर्भवताम् इष्यते इति चेत् इति। आख्यातस्य कर्तृकर्मणोः लक्षणा इति भवतः सिद्धान्तात्, कर्तृकर्मणोः लक्षणा इति भवताम् अभिप्रायः, परन्तु अनेन सूत्रेण तु शक्तिरेव सिद्ध्यति। अतः भवान् सूत्रं पुरस्कृत्य यदि वदति लक्षण इति न सिद्ध्येत् इति। अतः इदं हि इति आरब्धम्। इदं नाम लःकर्मणि च इत्यादि पाणिनीयम् अनुशासनम् इत्यर्थः। पदार्थे कर्तृकर्मरूपादिपदार्थे वृत्तौ शक्तौ तात्पर्यकल्पने अनुशासनस्य उभयत्र तत्कल्पने, पदार्थे वृत्तौ च तात्पर्यकल्पने गौरवादित्यस्ति। पदार्थो नाम कर्ता कर्म इत्यादि, वृत्तिः नाम शक्तिः, तात्पर्यकल्पने अनुशासनस्य तत्र उभयत्र पदार्थे विधिशक्तिः एवञ्च वृत्तौ इत्यादिकमुच्यते, गौरवं भवति। ननु प्रामाणिकत्वात् नेदं गौरवं दोषाय इत्यतः लाघवेन। तत्र किञ्चित् वक्तव्यमेव। लकारः कर्तरि इत्येतावन्मात्रेण बोधः न पर्यवस्यति। अत्र पूर्वं यदुक्तं लकारः कर्मणि कर्तरि इत्यदि उच्यते, बोधस्य पर्यवसानं न भवति। यतोहि तत्र एतदस्ति, वैयाकरणानामेव नियमः, अस्तिर्भवन्ति परः प्रथमपुरुषे अप्रयुज्यमानोऽस्ति। तर्हि लकारः कर्तरि कर्मणि भावे च किम् इति चेत् वाचकः इति किञ्चित् अध्याहर्तमेव भवति। वाचकः, लकारः वाचकः भवेत् इत्येवम् अस्ति। किञ्चित् अध्याहारः आवश्यकः एव। तथा सति लकारः बोधयति, वृत्त्या बोधयति इत्यादि कल्पनापेक्षया लकारः कर्तरि शक्तः अस्ति इत्येवं कल्पयितुं शक्यते। तथा सति गौरवं नास्ति। उभयत्र तात्पर्यकल्पने गौरवमिति पूर्वं निरूपितम्। तत्र अत्यन्तम् आवश्यकमेव, यतोहि तत्र आख्यातं नास्ति, आख्यातं किञ्चित् कल्पनीयमेव। लकारः कर्तरि अस्ति इत्यदि उच्यते तर्हि तत्र किं कालिकसम्बन्धेन अस्ति वा इत्यादि भवति। अतः केवलम् आख्यातस्य कल्पनेनापि नालं। लकारः कर्तरि अस्ति इत्येतावन्मात्र कल्पनेनापि नालम्, अपि तु लकारः कर्तरि शक्तः अस्ति इत्येवं किञ्चित् वक्तव्यं भवति। तथा सति उभयत्र तात्पर्यम् अन्यथा अनुपपत्तिरस्ति एव, कर्तरि किम् इत्येवं रीत्या।
अतः निराकाङ्क्षप्रतिपत्तिर्यावता न भवति तावता सर्वमध्यः क्रियते मीमांसकेनापि विषुजिता यजेत इत्यादिषु स्थलेषु स्वर्गकामः इत्यध्यः क्रियते एव तत्र गौरवं भवति यागस्वर्गयोः पुनः कार्यकरणभावान्तरकल्पने गौरवं भवति तदपेक्षया अत्र एवमेव यागः विधीयते इत्येवं तु न निरूप्यते अतः तत्र अध्याहारं स्वीकृत्य निरूपणं क्रियते चेत् शक्यार्थः अयम् इत्येवं यदि निरूप्यते चेत् शक्तिः पदार्थः उभयमपि लभ्यते अतः गौरवं नास्ति इति यदि उच्यते तर्हि अग्रिमकोटिः आरप्स्यते प्रामाणिकत्वम् अस्य अंशस्य प्रामाणिकत्वम् इति व्यवस्थाप्यते एवं गौरवं दोषाय न भवति इत्यतः लाघवेन कर्तरि शक्तौ कर्तृत्वं शक्यतावच्छेदकं वाच्यं कर्तृत्वञ्च कृत्याश्रयत्वं तच्च कृतिरेव तथा च कृतीनां नानात्वात् एकशक्यतावच्छेदका भावात् न कर्तरिशक्तिर्युक्ता तद्गौरवप्रसङ्गात् कर्तरि शक्ति स्वीक्रियते कर्तृत्वं शक्यतावच्छेदकं कर्तृत्वं नाम कृतिमत्वं नाम कृतिरेव कृतीनां नानात्वमस्ति इति कृत्वा अवच्छेदकभेदात् अवच्छेद्य कृतिरपि भिद्यते तथा सति एकः वाच्यवाचकभावः इति वक्तुं न शक्यते अनेके वाच्यवाचकभावाः स्युः गौरवप्रसङ्गात् अतः कृतौ एव आख्यातस्य शक्तिः कृतित्वं शक्यतावच्छेदकं तच्च जातिरूपमेव इति शक्यतावच्छेदकलाघवं स्पष्टमेव कृतौ यदि शक्तिः स्वीक्रियते कृतित्वं शक्यतावच्छेदकं भवति सा जातिः एका एव अतः अवच्छेदकभेदः इत्यादिकं किञ्चित् अत्र नास्ति अतः लाघवात् कृतौ शक्तिरवधार्यते इति भावः व्याख्येयत्वाच्चेति निरुक्तलाघवात् आख्यातस्य कृतौ एव शक्तिः लः कर्मणि इत्यनुशासनं तु कर्तृकर्मणोः निरूढलक्षणाग्राहकमेव एवञ्च तत्र तदाश्रयणे पाणिनीयमनुशासनं तात्पर्यग्राहकमेवेति न तद्विरोधः इति भावः लाघवात् पूर्वोक्तया युक्त्या कृतौ एव शक्तिः सूत्रं तु निरूढलक्षणपरतयापि व्याख्यातुं शक्यते व्याख्येयत्वाच्चेति निरुक्तलाघव आख्यातस्य कृतौ एव शक्तिः लः कर्मणि इत्यनुशासनं कर्तृकर्मणोः निरूढलक्षणतात्पर्यग्राहकमेव सूत्रमिदं कर्तरि निरूढलक्षणा अस्ति कर्मणि च निरूढलक्षणा इत्यस्मिन् अंशे तात्पर्यग्राहकं भवति किञ्च अत्र तदाश्रयणे पाणिनीयमनुशासनमेव तात्पर्यग्राहकम् अस्य शब्दस्य अस्मिन् अंशे निरूढलक्षणा अस्ति इति भवता कथमुन्नीयते अनुशासनबलादेव उन्नीयते इत्यर्थः अतः विरोधो नास्ति ननु आश्रयज्ञानं मानसमेवास्तु किं तस्य शाब्दत्वाग्रहेण इत्यतः कर्तुर्मानसत्वं मानसत्वमेव भवति इति उच्यते अन्यः श्रवः अस्ति तत्र मानसे कर्त्रादौ तत्र सङ्ख्यान्वयः न भवति इति दूषणं तत्र नाम मानसबोधविषयीभूते कर्तरि इत्यर्थः सङ्ख्यान्वये अनुपपत्तेः आख्यातवाच्येकत्वादिसङ्ख्याजाः अन्वय अनापत्तिः इत्यर्थः कस्याः सङ्ख्याजाः आख्यातोपात्तायाः सङ्ख्याजाः अन्वयो न स्यात् किमर्थं न हि शाब्दमशेब्देनान्वेति इति न्यायात् इति भावः शाब्दं शब्देन उपात्तः पदार्थः अशाब्देन पदार्थेन अन्वयं न प्राप्तुमर्हति इत्यर्थः इति न्यायात् एकत्वसंशयेति पाककर्ता एको न वेति संशयापत्तिः कथञ्चित् पूर्वोक्तं वार्यते चेत् इदं द्वितीयं दूषणमुक्तम् अवतरणिका सर्वं पूर्वम् अस्माभिः दृष्टा आसीत् चैत्र इत्यादि पदप्रयोगाभावे तन्निर्णायकस्य अभावादिति भावः भवतां मते तत्र आख्यातेन कर्ता न बुध्यते इत्यादि चैत्र इति पदप्रयोगः यदि नास्ति कर्ता कियान् इत्यपि भवता न गृह्यते अतः एकत्वसंशयः स्यात् कृदर्थविवरणाच्चेति पाचकशब्दः पचतीत्यनेन विव्रियते पाचकशब्दश्च पाककर्तृबोधकः इति तु अत्यन्तं स्पष्टम्
पचति इत्यस्य कर्तृबोधकत्वे तस्य विव्रियमाणशब्दसमानार्थकत्वाभावात् विवरणत्वमेव भज्येत। अतः पचति इत्यतोऽपि कर्तृबोधः आवश्यकः इति भावः। कृदर्थविवरणाच्च इति पाचकशब्दस्य पचति इत्यनेन विवरणं क्रियते विव्रियते। पाचकशब्दस्य अर्थः निश्चितः अस्ति पाककर्ता इति, यतोहि णुल् कर्तरि विहितः अस्ति। यदि पचति इत्यस्य कर्तृपर्यन्तम् अर्थः न स्वीक्रियते तर्हि कर्तृबोधकत्वे तस्य विव्रियमाणशब्दसमानार्थकत्वं न स्यात्। विव्रियमाणशब्दः पाचकशब्दः, तस्य शब्दस्य तेन शब्देन सह समानार्थकत्वं पचति इत्यस्य नैव स्यात्। अतः पचति इति विवरणमेव न भवति, तस्य विवरणत्वमेव भज्येत। अतः पचति इत्यतोऽपि अवश्यं कर्तृबोधः अस्ति इति स्वीकार्यं। यस्य विवरणं क्रियते विवरणशब्दयोः समानार्थकत्वम् अपेक्षते इति न्यायेन। आश्रयज्ञानं स्मरणरूपमिति पक्षेऽपि एतद्दोषतादवस्थ्यं। ग्रन्थे कण्ठतः नोक्तं तदस्माभिः अतिदेष्टव्यं दूषणम्। अतस्तत्पक्षोऽपि अयुक्तः इति बोध्यं स्वमतमुपसंहरति अत इति। शाब्दत्वमेवेत्येव शब्देन मानसत्वस्मरणत्वयोर्निरासः। अनन्तरं कर्तुः शाब्दत्वे लाघवप्रदर्शनम् युक्तं चैतत् इतोपि तत्र युक्त्यन्तरं प्रदर्श्यते। कर्तुः शाब्दत्वे लाघवप्रदर्शनं युक्तं चैतत्। किमर्थं पूर्वं पाचकः इत्यादि विवरणानुरोधेन कर्तरिशक्तिः इत्यादि कर्तरिलक्षण इत्यादि उक्तं। तत्र लक्षण इति आख्यातेन कर्तृबोधः अस्त्येव इत्यंशस्तु निरूपितः। तत्र अनुशासनानुरोधेन पूर्वं कर्तृबोधो भवति, कर्तरिलक्षण अस्ति इत्येवं निरूपितं। परन्तु मीमांसकानां सामान्यतः अयं नियमः अस्ति, वाच्यवाचकभावः युक्त्यधीनः अस्ति। तत्र आचार्यैः नोपदिश्यते। तर्हि वाच्यवाचकभावः आचार्यैरुपदिश्यते इत्येवम् अस्ति, वार्तिकादिकम् अस्ति। अतः तदनुसारेण आचार्यैः यथा भवता वृत्तौ शक्तौ तात्पर्यं नास्ति सूत्रस्य गौरवमस्ति इति, तर्हि वृत्तौ अपि तात्पर्यं नास्ति गौरवमस्ति, पदार्थमात्रं बुध्यते इति वक्तव्यम्। वृत्तौ अपि तात्पर्यं नास्ति तर्हि तेन अनुशासनेन लक्षणा कथं सिद्ध्यति भवतां मध्ये? भवता वृत्तौ एव वार्यते, वृत्तिः एव वृत्तौ सूत्रस्य तात्पर्यं नास्ति इति यदि वार्यते तर्हि वृत्त्यन्तर्भूतलक्षणायां वा तात्पर्यग्राहकं तत् सूत्रं कथं भवति? नैव भवितुमर्हति। व्यापकस्यैव यदि निरासः कृतः, व्याप्यं तत्र कथम् अङ्गीकर्तुं शक्येत? एवम् आपत्तिरस्ति। अंशद्वयमुक्तं। मीमांसकानां मते व्याकरणाधीनः शक्तिग्रहः इति सर्वत्र न भवति, यतोहि वार्तिकमप्यस्ति। किञ्च पूर्वं यद् निरूपितं किमिति तदेव अत्र ईषत् विरुध्यते उक्तरीत्या। वृत्तौ तात्पर्यं नास्ति इत्युक्तं, तर्हि वृत्त्यन्तरभूतलक्षणायां तात्पर्यं भवति इति तु कथं वक्तुं शक्यते? अनुपपत्तिरस्ति किल इति च युक्तम् इति युक्त्यन्तरेण तत्र उच्यते। किं युक्तम् इति चेत् कर्तरि शक्तिर्न लक्षण कृतवेव शक्तिः इत्येवं कर्तरि लक्षण। कर्तरिलक्षण इति तु युज्यते आख्यातोपात्तसङ्ख्याप्रकारकशाब्दबोधं प्रति आख्यातपदस्य प्रथमान्तपदापेक्षया उपस्थितत्वेन आख्यातपदजन्य उपस्थितित्वेन कारणत्वकल्पने लाघवात्। इदानीं भवतां मते किमस्ति? आख्यातोपात्तसङ्ख्या प्रकारकशाब्दबोधसङ्ख्यायास्तु मुख्यविशेषत्वं नास्ति एव, संख्याप्रकारविधरेव भासते। तत्र
आख्यातपदस्य प्रथमान्तपदापेक्षे उपस्थितत्वेन नाम शीघ्रोपस्थितत्वेन इति भवता प्रथमान्तपदजन्य तत्र उपस्थितत्वेन इति न क्षन्तव्यः उपस्थितित्वेन इति आख्यात प्रथमान्तपद अपे अत्र उपस्थितत्वेन इत्येव सम्यक् इति भाति उपस्थितत्वेन अग्रे उपस्थितित्वेन इति सम्यक् अस्ति प्रथमान्तपदापेक्षे शीघ्रम् आख्यातपदम् उपस्थितम् प्रथमान्तं तु अन्यत् अत्यन्तं विप्रकृष्टमस्ति इदं तु शीघ्रम् उपस्थितम् आख्यातपद अतः आख्यात नाम उपस्थितिकृतलाघव आख्यातपदजन्य उपस्थितित्वेन कारणत्वं कल्पनीयम् आख्यात उपात्त संख्या प्रकारक शाब्दबोधं प्रति संख्यानिष्ठ प्रकारता निरूपित विशेषता संबंधेन शाब्दबुद्धित्वावच्छिन्नं प्रति आख्यातपदजन्योपस्थितित्वेन विशेषता संबंधेन आख्यातपदजन्योपस्थितिः कारणम् इत्येति उच्यते लाघव तर्हि आख्यातेन उपात्तः कश्चन अर्थः तत्रैव संख्यान्वेति इति उच्यते तर्हि महत् लाघवमस्ति तर्हि स च कः कर्ता वस्तुतः अस्मिन् मते लक्ष्ये कर्तरि संख्यान्वयो नास्ति भावनायामेव संख्यान्वयः तथापि परमत दूषणार्थमिदमुच्यते भवता विप्रकृष्टेन पदेन उपस्थिते अर्थे संख्यायाः अन्वयः स्वीकर्तव्यः तदपेक्षया लाघवात् कार्यकरणभावः एव अन्यथा भवति उपस्थितिकृतलाघवानुरोधेन आख्यातपदजन्य उपस्थितिः शीघ्र भवति अतः तादृश उपस्थितिविषयीभूते एव संख्यान्वयः युज्यते इत्येवं कारणत्वकल्पने लाघवात् अतः लाघवात् उक्त लाघवानुसारेण अनुशासनानुरोधेन अनुशासनात् धर्मिज्ञानानुरोधात् अत्यन्तं पूर्वमुक्तं पचति एतावन्मात्रमुक्तं च कीदृग्विधः इत्येवं प्रश्नो भवति तादृशप्रश्नोपपादकं धर्मिज्ञानमावश्यकम् इति अतः कर्त्रादौ लक्षणा स्वीक्रियते तत्समर्थयते युक्तं चेति एतत् युक्तं च एतत् युक्तं चकारः एतत् आश्रयज्ञानस्य शाब्दत्वं युक्तमित्यर्थः युक्तत्वमेव दर्शयति आख्यातोपात्तेति नैयायिकैः तत्प्रकारकशाब्दबोधं प्रति प्रथमान्तजन्योपस्थितेः कारणत्वं स्वीक्रियते तत्प्रकारकसंख्याप्रकारकशाब्दबोधं प्रति आख्यातोपात्तसंख्याप्रकारकशाब्दबोधं प्रति प्रथमान्तपदजन्योपस्थितेः अन्यविशेषणीभूत अर्थ विषयकोपस्थितेः कारणत्वं स्वीक्रियते तत्र उच्यते प्रथमान्तपदापेक्षया आख्यातपदस्य शीघ्रम् उपस्थितत्वात् एकपदोपात्तत्वात् तत्पदजन्योपस्थितिर्हेतुत्वकल्पने लाघवम् इति भावः प्रथमान्तपदं तु अत्यन्तं विप्रकृष्टम् आख्यातदृष्ट्या अतः आख्यातपदं तावत् शीघ्रम् उपस्थितम् अतः उपस्थितिकृतलाघवात् एकपदोपात्तत्वात् शीघ्रोपस्थितिः शीघ्रोपस्थितिवशात् उपस्थितिकृतलाघवमस्ति इति कृत्वा तत्पदजन्योपस्थितेरेव हेतुत्वं कल्प्यते इति लाघवम् कर्तरि लक्षणावादं सहेतुकमुपसंहरति अत इति लाघवात् संख्याप्रकारकबोधं प्रति आख्यातपदजन्योपस्थितेः कारणत्वकल्पना लाघवात् इदानीमेव उक्तम् अनुशासनात् लः कर्मणि च भावे च कर्मकेभ्येत्यनुशासनात् धर्मिज्ञानानुरोधात् प्रश्नोपपादकतज्ज्ञानानुरोधात् कर्त्रादौ आदिना कर्मणि कर्त्रादौ लक्षण कर्तरि कर्मणि च लक्षण स्वीक्रियते एवम् उत्तरकाले कर्तुः संसर्गविधिना भानम् इति मतनिराकरणं मध्ये मतान्तरमपि अस्ति कर्तुः संसर्गविधिना भानं भवतु इत्येव एतेन एकत्वादेः अस्मन्मते कर्त्रादिघटितसामानाधिकरण्यसम्बन्धेनैव भावनान्वयात् कर्त्रादेः सांसर्गिकविषयतयैव बोधः इत्यपास्तम् एकत्वादिकम् अस्मन्मते कर्त्रादिघटितसामानाधिकरण्यसम्बन्धेन स्वाश्रयकर्तृसमवेतत्वसम्बन्धेन भावनायाम् अन्वेति आख्यातोपात्तमेकत्वं
स्वाश्रयकर्तृसमवेतत्वसम्बन्धेन भावनायाम् अन्वेति इति स्वीक्रियते। अतः कर्द्रादेः सांसर्गिकविषयत एव बोधः यद्यत् पूर्वं निरूपितं तदिदं सर्वम् उपपादयितुं शक्यते। संसर्गविधयैव यदि कर्तृबोधः अस्ति तर्हि तत्र दोषः न भवति। कर्तृबोधस्तु अस्ति एव, कर्तृबोधः अस्माभिर्नैव निराकृतः इति कश्चित् ब्रूयात्। अतः कर्तुः एकत्वसंशयः, कर्तरि एकत्वसंशयः इत्यादिकमपि तत्र न भवति इत्यादि। रोचते पाककर्ता एको न वा इत्यस्य संशयस्य पचतीत्यतः विदास अनुपपद्यते। किमर्थं संसर्गविधया बुद्धः एव अस्ति कर्ता, परन्तु पाककर्ता एको न वा इति संशयस्य पचतीत्यतः विदासो न स्यात्। सांसर्गविधया कर्ता यदि भासते तर्हि पाककर्ता एको न वा इत्यादि न स्यात्। अस्य अभिप्रायः कः इति चेत् सर्वत्र सामानाधिकरण्यं न घटते। पच्यते इत्यत्रापि एकत्वं बुध्यते, तच्च एकत्वं कृतो सामानाधिकरण्यसम्बन्धेनान्वेति इति न भवति। किमर्थं? चैत्रैः पच्यते। तर्हि इदं चैत्रे तण्डुलः पच्यते, तर्हि तण्डुलनिष्ठम् एकत्वमस्ति, तण्डुले कृतिर्नास्ति, अतः सामानाधिकरण्यमिति न घटते। सामानाधिकरण्यमिति सार्वत्रिकी रीतिर्न भवति। कर्तरिप्रयोगे सामानाधिकरण्यं, कर्मणिप्रयोगे अन्यथा संसर्गः इति वक्तव्यं। भवतु तथा, तत्र श्रमः नास्ति, परन्तु नियमेन संसर्गविधया कर्ता भासते इति तु न भवति। अतः पुनः कश्चन श्रमः भवति तत्र। सार्वत्रिकत्वाभावात् कर्मणि प्रयोगे एवं वक्तुं शक्यते, पाककर्ता एको न, कर्मणि प्रयोगे दूषणमिति न, सामानाधिकरण्यम् इति यदि उच्यते अत्र अनुपपत्तिः भवति। सर्वत्र सामानाधिकरण्यम् इत्यादि वक्तुं न शक्यते इत्येवम्। अतः पाककर्ता एको न वा इति संशयः तत्र पचतीत्यतः विदास अनुपपत्तिः। पचति इत्यनेन तस्य वक्तुं न शक्यते। किञ्च कृत्युत्तरकाले कर्ता सामान्यतः इदं वारयितुं शक्यते। पाककर्ता एको न वा इत्यत्र भवतामपि मते लक्षणा स्वीक्रियते। धात्वर्थ अनुकूल कृति कर्ता इत्येवमर्थः। एकत्वं तु शुद्धे कर्तरि अन्वितमस्ति भवतां मते। भवतां मते नाम मीमांसकमते। मीमांसकमते एकत्वं शुद्धे कर्तरि अन्वितमस्ति, लक्षणा स्वीक्रियते। वस्तुतः कृतो एव अन्वयः, परन्तु एकत्वं कर्तर्यन्वेति इत्येवम् अभिप्रेत्य तैः उच्यते। इदानीं सर्वं निरूप्यमाणमस्ति इति कृत्वा तथा अत्र निरूपणं क्रियते। तर्हि पाकानुकूलकृतौ अन्वितं यत् कर्तृत्वं तदनुसारेण पाककर्ता एकः इत्येवं भवता वक्तव्यं। तर्हि मयापि तथा वक्तुं शक्यते। कृतिसमानाधिकरणमेकत्वं चेत्, पाकानुकूलकृतिसमानाधिकरणमेकत्वं चेत् नियमेन पाककर्ता एकः इत्येवं वक्तुं शक्यते। अतः पचति इत्यनेन विदासः कर्तुं शक्यते इति यदि उच्यते तर्हि अग्रे धर्मितावच्छेदकविशिष्टधर्मिज्ञानाभावात् पाककर्ता कः इति संशयनापत्तेश्च। कर्तृत्वेन कर्तृबोधो नास्ति, धर्मितावच्छेदकविशिष्ट धर्मज्ञानमेव न जातं, कर्तृत्वविशिष्टकर्तृबोधो नास्ति, तर्हि विशेषतः जिज्ञासा न भवति पाककर्ता। विशेषतः जिज्ञासा नाम विशेषविषये जिज्ञासा सा न स्यात्। पाककर्ता कः? विशेषविषयजिज्ञासां प्रति सामान्यविषयकज्ञानं पूर्वं कारणं। सामान्यतः ज्ञातं चेत् विशेषतः पुनः जिज्ञासा भवति। सामान्यतः धर्मितावच्छेदकविशिष्ट कर्तृत्वविशिष्टकर्तृ यदि ज्ञानं जातं, कर्तृत्वन्यूनवृत्तिधर्मावच्छिन्नः कर्ता कः इति तु विशेषतः जिज्ञासा भवितुमर्हति। तद्वत् इदानीं भवता वक्तुं न शक्यते सामान्यतः धर्मज्ञानमेव न जातम् इति द्वितीयं दूषणं। सामान्यतः तत्र एतत् न भवति, संशयः न स्यात्।
धर्मज्ञानं नास्ति इति उक्तवान्। इदं किम् अभिप्रेत्य धर्मितावच्छेदकविशिष्टधर्मिज्ञानं नास्ति इति। यदि संसर्गविधया भानं स्वीक्रियते, संसर्गविधस्थले सामान्यतः तत्र वैशिष्ट्यादिकं न बुध्यते। वैशिष्ट्यं च तत्र वैशिष्ट्यं नाम सम्बन्धः, सम्बन्धे पुनः वैशिष्ट्यं न भवति। धर्मितावच्छेदकविशिष्टधर्मी इति कर्तृत्वविशिष्टः कर्ता, पुनः संसर्गकुक्षौ पुनः अन्यः संसर्गः इत्यादिकं स्यात्, तत्तु न भवति। संसर्गः एवं शुद्धः भासते तत्र, तत्र पुनः विशेषविशेषणभावः संसर्गे इत्यादि नास्ति। विशेषणविशेष्यभावयोर्मध्ये संसर्गः अस्ति, संसर्गे पुनः विशेषणविशेष्यभावः भवति इत्यादि निरूपणं न घटते। अतः एतदभिप्रायेण इदं दूषणं। धर्मितावच्छेदकविशिष्टधर्मिज्ञानं संसर्गविधया कर्तुर्भानं भवति चेदपि न भवति, यतोहि कर्ता संसर्गकुक्षौ प्रविष्टः, तत्र पुनः विशेषणविशेष्यभावः पृथक् न भवति। एवम् अन्यत्र स्वीक्रियते एव, समवायत्वेन समवायः तत्र निवेश्यते, साध्याभाववदवृत्तित्वम् इत्यादि पञ्चलक्षण्यामस्ति। समवायतस्तत्तद्व्यक्तित्वेन संयोगत्वेन संयोगः निवेश्यते, समवायत्वेन इत्यादिकं बन्धावच्छिन्नत्वं निवेश्यते इत्यादिकमप्यस्ति। तत्र संसर्गविधता इति नास्ति चेदपि अन्यत्रापि वक्तुं शक्यते। द्रव्यत्वघटित स्वाश्रय तत्र तत् गुणादीनां द्रव्यस्य समवायकारणत्व अकल्पने सति एवं दूषणमस्ति। नीले नीलोत्पत्तिः स्यात्, तद्वारणकाले एवं सम्बन्धः उक्तः। स्वाश्रयद्रव्यवृत्तित्व, स्वाश्रयद्रव्यसमवेतत्व, स्वसमायद्रव्यसमवेतत्व, स्वसमायसमवेतद्रव्यत्वम् इत्येवं किञ्चित् उक्त्वा तत्र संसर्गविधया तत्काले द्रव्यत्वं न तथा सति संसर्गविधया द्रव्यत्वं भासते इति कृत्वा, वस्तुतः संसर्गविधया द्रव्यत्वं नैव प्रविष्टं, द्रव्यमेव प्रविष्टं, तद्वृत्तिद्रव्यत्वम् अपि तैः स्वीकृतमस्ति। एवं रीत्या द्रव्यत्वजाते सिद्ध्यति इत्येवम् उक्तमासीत्। तदनुसारेण यदि उच्यते संसर्गविधया भासमाने स्थलेपि तत्र किं भवति, विशिष्टबोधो भवति। अतः तत्र उक्तं धर्मितावच्छेदकमिति। संसर्गविधया विशिष्टस्य बोधः भवितुमर्हति, तद् धर्मितावच्छेदकं नाम किं, विशेष्यतावच्छेदकं। विशेष्यतावच्छेदकविशिष्टधर्मिज्ञानमिति नास्ति, तादृश तद्विशेषविषयकजिज्ञासा, तादृशधर्मितावच्छेदककर्तृत्वन्यूनवृत्ति धर्मावच्छेदेन या जिज्ञासा सा उपपादयितुं न शक्यते इत्येवं रीत्या अस्याः शङ्कायाः अस्य एतद् तात्पर्यमस्ति, अस्याः पङ्क्तेः तात्पर्यमस्ति। तत्र धर्मितावच्छेदकविशिष्टधर्मिज्ञानं संशयं प्रति कारणम् इति भवतु नाम, संसर्गविधया प्रविष्टविषयेपि यथा भवता पूर्वं विशेषतः निरूपणं क्रियते, तत्र विधि प्रयुक्ता भावना प्रयोज्यत्वं च कीदृशम् इति विशेषतः जिज्ञासा भवतामपि भवति इति कृत्वा अग्रे पुनः विचारः क्रियते। तद्वत् अत्र कर्ता तु बुद्धः, मीमांसकैरेव पूर्वं तथा निरूपितमासीत्। मृदस्ति भूतले घटः अस्ति इत्यादौ कश्चन बुद्धः, अनन्तरं विशेषतः जिज्ञासा क्रियते, संसर्गविशेषः उत्तरकाले लभ्यते। यथा तद्वत् भावनाविधिप्रयुक्त इत्येव सामान्यतः बोधो भवति। सर्वोपि तत्र प्रथमतः पुरुषेण अवधार्यते इति तु नास्ति, अनन्तरं विशेषतः प्रयोज्यत्वं च कीदृशमिति विचार्यते, तदुत्तरकाले एतादृशप्रयोज्यत्वम् इत्येवं विशेषतः। तद्वदत्रापि कर्ता सामान्यतः बुद्धः, कीदृशः सः इति पुनः जिज्ञासा भवितुमर्हति। भवतैव पूर्वमेव अंशः निरूपितः, धर्मितावच्छेदकविशिष्टधर्मज्ञानं तर्हि भवता प्रयोज्यत्वसंसर्गकाले स्थले कथं निरूप्यते? यदि तन्न निरूप्यते, भवता अग्रे गत्वा संसर्गविशेष उन्नयनमपि कर्तुं न शक्येत इति अत्र स्वारस्यमुद्भाव्यते। अग्रे उक्तम् अनुशासनवैयर्थ्यापत्तेश्च लक्षणात्। अनुशासनस्य व्यर्थता स्यात्,
तत्र शक्त्या कर्तरि किम् इत्यादि अनुपपत्तिरस्ति। अतः कर्तरि तत्र वृत्तिः इत्येव अवश्यं वक्तव्यं भवति। अतः अनुशासनम् अत्यन्तं व्यर्थमापद्येत, वैयर्थ्यमाभूदित्येतदर्थं लक्षणा स्वीक्रियते इत्येवम् अभिप्रायः अस्ति। किञ्च पचति पचतीति पाचकः इत्यादिकम् अप्यस्ति। एवम् अत्र अंशत्रयेन निरूपितं। संशय एतद्विदासो न स्यात्। अत्रापि धर्मितावच्छेदकविशिष्ट इत्यादि तत्रापि सः संशयः स्यात्, अनुशासनस्य व्यर्थता स्यादित्येवम्। तत्र पुनः कर्त्रादेः सांसर्गिकविषयेतरभानमिति वादिनां मतं निराकरोति एतेन अपास्तम् वक्ष्यमाणदोषेण दोषत्रयमस्ति। एतेन इत्यस्य अर्थं विवृणोति पाककर्ता। विदास अनुपपत्तेः पाककर्ता एको नम इत्यादि। एतेन इत्यस्य अर्थमित्यस्य एतेन इति दूषणम्, एतेन इत्यस्य पक्षस्य दूषणम्, एतेन केन हेतुना, एतेन हेतुना अपास्तं, केन हेतुना इत्यस्य विवरणम् इतः आरभ्य एतावत्पर्यन्तम्। विदास अनुपपत्तेः पचति इत्यतः पाकानुकूलकृतिमात्रविषयकबोधोदयात्। कृतिपर्यन्तं पाकानुकूलकृतिरित्येव बुध्यते, कर्तुर्बोधो नास्ति। अतः सा शङ्कायाः विदासो न भवति। अनुशासने इति लः कर्मणि च भावे इत्यादि पाणिन्यनुशासनवैयर्थ्यापत्तेः इत्यर्थः। अनुशासनं नाम लः कर्मणि इत्यनुशासनम् इत्येवम् अत्र अनुपपत्तिरस्ति। पुनः लक्षणायां किं तात्पर्यग्राहकम् इत्यादि उच्यते, तदग्रिमकक्षायां पश्यामः। नमस्कारः।